महाभारतम्। मैत्रेयस्य गमनानन्तरं किम्मीरस्य वधः कथं जातः इति धृतराष्ट्रः विदुरं पृष्टवान्। विदुरः तं वृत्तान्तं एवं विवृतवान्। वनवासार्थं प्रस्थिताः पाण्डवाः दिनत्रयं यावत् प्रयाणं कृत्वा अर्धरात्रे वने गच्छन्तः आसन्। तस्मिन् वने एव किम्मीरः वसति स्म। किञ्चित् दूरं यदा गतं तदा कश्चित् भयङ्करः राक्षसः मुखम् उद्घाट्य हस्तौ प्रसार्य अट्टहासं कुर्वन् तेषां पुरतः स्थितवान्। तस्य रक्तवर्णीये नेत्रे, श्वेतवर्णीये दंष्ट्रे, शिरसि स्थिताः केशाः, कृष्णवर्णीयं शरीरं च द्रष्टुषु भयं जनयन्ति स्म। तस्य आक्रोशं श्रुत्वा प्राणिनः अपि भीत्या धावितवन्तः। तस्य हस्ते ज्वलन्ती पञ्जिका आसीत्। पाण्डवाः, तेषां पृष्ठतः स्थिताः ब्राह्मणाः, द्रौपदी च तं राक्षसं दृष्टवन्तः। द्रौपदी तु भयेन नेत्रे निमीलितवती। आचार्यः धौम्यः राक्षसस्य नाशनार्थं मन्त्रोच्चारणं कृतवान्। धर्मराजः तं राक्षसं पृष्टवान्, भवान् कः? किमर्थं भवान् एतस्मिन् वने वसति इति। तदा राक्षसः उक्तवान्, अहं बकासुरस्य अनुजः किम्मीरः। काम्यकवने अहं स्वेच्छया सञ्चरन् अस्मि। अहं मानवान् मारयित्वा खादामि इति कारणतः मानवाः अत्र न आगच्छन्ति एव। तत् भवतु नाम, भवन्तः किमर्थम् अत्र आगताः? अहम् इदानीम् एव भवतः सर्वान् खादिष्यामि इति। धर्मराजः तम् उक्तवान्, वयं पाण्डवाः, मम नाम धर्मराजः, एते मम 4 सहोदराः। विधेः अनन्तलीलया वयम् एतादृशीं परिस्थितिं प्राप्तवन्तः स्मः। बलवान् अपि मानवः विधिनियमं परिवर्तयितुं न शक्नोति। देवाः अपि विधिनियमेन बद्ध्वा दृश्यन्ते। एवं स्थिते सामान्यमानवानाम् अस्माकं का कथा? विधिविलसितं नितरां विचित्रं घोरं च। ये विधिशापेन ग्रस्ताः भवन्ति ते एव तस्य घोरताम् अवगन्तुं शक्नुवन्ति। सर्वं पूर्वजन्मनः कर्मणः फलम्। वयं केनचित् नियमेन बद्ध्वा स्मः इदानीम्, अतः वनवासार्थम् अत्र आगताः स्मः इति। तच्छ्रुत्वा किम्मीरः, एवं वा? एषः एव वा भीमः नाम? एषः भीमः मारणीयः इति बहुकालतः अहं प्रतीक्षमाणः आसम्। एषः मम अग्रजं बकं मारितवान्। मम मित्रं हिडिम्बं मारयित्वा तस्य अनुजां हिडिम्बां परिणीतवान् अस्ति। एषः बुद्धिविहीनः दुष्टः एतत् वनम् आगत्य इदानीं मम हस्तं गतः अस्ति। एतस्य रक्तं बकहिडिम्बादिभ्यः अर्पयामि। भवतां पुरतः एव एतस्य रक्तं पीत्वा मांसं च खादित्वा प्रतीकारं साधयामि इति उक्तवान्। तदा धर्मराजः महता कोपेन, भोः दुष्ट, तूष्णीं तिष्ठतु इति उक्तवान्। भीमः किञ्चित् वृक्षं स्वीकृत्य किम्मीरेण सह युद्धार्थम् उद्युक्तः। अर्जुनः अपि गाण्डीवं स्वीकृत्य बाणं योजयित्वा युद्धार्थं सिद्धः अभवत्। तदा भीमः अर्जुनं निवारयन्, अर्जुन, भवान् तिष्ठतु, एतं दुष्टम् इदानीम् अहम् एव यमपुरीं प्रेषयिष्यामि इति वदन् हस्ते स्थितं वृक्षं किम्मीरस्य उपरि क्षिप्तवान्। किम्मीरः एतस्मात् भीतः सन् स्वहस्ते विद्यमानां पञ्जिकां भीमस्य उपरि क्षिप्तवान्। भीमः तां पञ्जिकां वामपादेन निवारितवान्। अनन्तरम् उभौ अपि एकैकं वृक्षम् उत्पाट्य परस्परं प्रहरन्तौ युद्धं कृतवन्तौ। शिलाखण्डैः परस्परं ताडितवन्तौ।
एवं भीकररूपेण उभौ अपि युद्धं कृतवन्तौ। अल्पे एव काले भीमेन ज्ञातं यत् राक्षसस्य शक्तिः न्यूना जायमाना अस्ति इति। अतः सः किम्मीरं हस्ताभ्यां सुदृढं गृहीत्वा उपरि उन्नीय वेगेन भ्रामयित्वा बलात् अधः पातितवान्। तस्य उदरस्य उपरि पादं स्थापयित्वा सिंहगर्जनं कुर्वन् तस्य शिरः पादौ च गृहीत्वा भग्नं कृतवान्। तदा राक्षसः भयङ्करम् आक्रोशनं कुर्वन् मृतः जातः। भीमः तस्य शवं दूरे क्षिप्तवान्। एतस्मात् अरण्ये सर्वेऽपि राक्षसभीतितः मुक्ताः अभवन्। अनन्तरं सर्वे पाण्डवाः द्रौपदी धौम्यः च भीमं महता सन्तोषेण श्लाघितवन्तः। विदुरस्य मुखात् सर्वं वृत्तान्तं श्रुत्वा धृतराष्ट्रः दीर्घं निश्वासितवान्। शिरः अवनमय्य चिन्ताक्रान्तः अभवच्च। पाण्डवाः द्यूते पराजिताः इति वार्तां श्रुत्वा यादवाः पाञ्चालाः च तान् द्रष्टुम् अरण्यम् आगतवन्तः। यादवैः सह आगतः कृष्णः अश्रूणि स्रावयन् कोपेन पापिभिः दुःशासन शकुनी कर्णादिभिः कृतम् अन्याय्यं नितरां निन्द्यम्। तथापि भवता सहनया तत्सर्वं सोढवन्तः। भवतां सहना अपूर्वा एव। धर्मानुयायिनां भवताम् एतादृशं कष्टम् आगतं यत् तत्तु नितरां खेदावहम्। एतादृशानां कष्टानां कारणीभूतानां तेषाम् अधर्मीयाणां मारणम् एव उचितम्। तान् सर्वान् मारयित्वा धर्मराजस्य राज्याभिषेकं करिष्यामः इति उक्तवान्। द्रौपदी दृष्टद्युम्नप्रभृतिभिः पाञ्चालैः सह कृष्णस्य समीपम् आगत्य कौरवैः कृतानि अपमानकराणि कृत्यानि उक्त्वा रोदनं कृतवती। कृष्णः तस्याः सान्त्वनं कुर्वन्, द्रौपदी, भवत्याः अपमाननं ये दुष्टाः कुर्वन्तः ते निश्चयेन नष्टाः भविष्यन्ति। भवती यावत् दुःखम् अनुभूतवती ततोपि अधिकं दुःखम् अनुभविष्यन्ति तेषां पत्न्यः। अचिरात् एव पाण्डवाः राजानः भविष्यन्ति। भवती राज्ञी भविष्यति इति उक्तवान्। अर्जुनः द्रुपदः च द्रौपद्याः सान्त्वनं कृतवन्तौ। अनन्तरं कृष्णः धर्मराजम् उक्तवान्, द्यूतक्रीडसमये यदि अहं द्वारकायाम् अभविष्यं तर्हि अपरिचितः इव तत्र आगत्य भवतां साहाय्यम् अकरिष्यम्। यदि अहं तत्र अभविष्यं तर्हि द्यूतम् एव न अभविष्यत्। दुर्योधनं सम्यक् बोधयेयम्। यदा अहं द्वारकां प्रत्यागतवान् तदा युयुधानः भवतां विषयं सर्वम् उक्तवान्। अनुक्षणम् एव अहं भवतः सर्वान् द्रष्टुम् आगतवान् इति। तेषु दिनेषु भवान् द्वारकायां किमर्थं न आसीत्? कुत्र गतवान् आसीत् इति कृष्णं पृष्टवान् धर्मराजः। राजसूययागसमये शिशुपालम् अहं मारितवान्। अतः तस्य अनुजः साल्वः अस्मान् द्विषन् आसीत्। तस्मात् तेन सह युद्धं कर्तुं सौभनगरं गतवान् आसम् इति उक्त्वा कृष्णः तां युद्धवार्तां विस्तरेण निवेदितवान्। अहं राजसूययागसमये शिशुपालं मारितवान् इति वार्तां ज्ञात्वा साल्वः सौभनामकेन विमानेन आगत्य द्वारकायाः उपरि आक्रमणं कृतवान्। तदा अहम् इन्द्रप्रस्थनगरे आसम्। अतः उग्रसेनः साल्वेन सह युद्धं कर्तुं सैन्यं सज्जीकृत्य गदः साम्बः इत्यादीन् नियोजितवान्। युद्धे प्रद्युम्नः पराक्रमेण साल्वसैन्यं छिद्रीकृतवान्। तावती काले अहम् इन्द्रप्रस्थतः द्वारकाम् आगतवान्। प्रवृत्तं सर्वं ज्ञात्वा साल्वस्य मारणं यावत् न करिष्यामि तावत् द्वारकां न प्रवेक्ष्यामि
इति प्रतिज्ञां कृत्वा अहं युद्धार्थं प्रस्थितवान्। एतां वार्तां ज्ञात्वा साल्वः सौभविमानेन समुद्रतीरदिशि गतवान्। अहम् अपि तम् अनुसृत्य गतवान्। साल्वः स्वविमानं समुद्रस्य उपरि आकाशे स्थगयित्वा हसन् युद्धार्थं मम आहूतवान्। सः अदृश्यरूपेण स्थित्वा युद्धं करोति स्म। तस्य आकारः, तदीयः रथः, अनुचराः वा मया न दृश्यन्ते स्म। अतः मया प्रयुक्ताः बाणाः तं न स्पृष्टवन्तः एव, परन्तु तेन प्रयुक्ताः बाणाः मम उपरि पतिताः। एतद् दृष्ट्वा विमाने स्थिताः साल्वस्य अनुचराः करताडनं कृतवन्तः। तं ध्वनिम् अनुसृत्य अहं बाणान् तस्यां दिशि प्रयुक्तवान्। एतस्मात् केचन मृताः, परन्तु विमानस्य साहाय्येन साल्वः मायायुद्धं यशस्वितया समापितवान्। मम सारथेः दारुकस्य मनसि भावना आगता यत् अस्माभिः जयः न प्राप्येत इति। एतादृशां भीकरपरिस्थितौ कृतवर्मणा प्रेषितः कश्चित् दूतः मम समीपम् आगत्य, साल्वः अदृश्यरूपेण द्वारकां प्रविश्य भवतः पितरं वसुदेवं मारितवान् इति उक्तवान्। एतस्यां वार्तायां कथं विश्वासः करणीयः इति यावत् अहं चिन्तयन् आसं तावता वसुदेवस्य शवः आकाशात् पतन् मया दृष्टः। एतद् दृष्ट्वा निस्सहायकः अहं रथात् पतितवान्। एतस्मात् मम सैन्ये महान् कोलाहलः आरब्धः। एतत् सर्वं साल्वस्य माया इति अहं झटिति ज्ञातवान्। अन्ते अहं चक्रायुधस्य प्रयोगं कृत्वा साल्वं, तस्य विमानम्, अनुचरान् च नाशितवान्। युद्धं सर्वं समाप्य यावत् अहं द्वारकाम् आगतवान् तावता भवन्तः वनवासं गतवन्तः इति वार्तां ज्ञातवान्। अनुक्षणम् एव भवतः सर्वान् द्रष्टुम् अत्र आगतवान् इति। पाण्डवान् द्रष्टुम् आगताः यादवाः, पाञ्चालाः, कैकेय्याः च गतवन्तः। पाण्डवाः वनवासं कुर्वन्तः अग्रिमयुद्धविषये चिन्तयन्तः आसन्। एकदा धर्मराजः अर्जुनम् उक्तवान्, अर्जुन, पूर्वं वृतासुरात् भीताः देवताः स्वशस्त्राणि इन्द्रस्य समीपे स्थापितवन्तः आसन्। प्रतिस्मृतिनामिकां विद्यां व्यासमुनिः मां बोधितवान्। भवान् तस्य विद्यायाः द्वारा इन्द्रात् शस्त्राणि आनयतु। अग्रिमदिनेषु भीष्मः, द्रोणः, कर्णः इत्यादिभिः सह युद्धं कथं करणीयम् इति यदा चिन्तयन् आसम्, तदा व्यासमुनिः प्रत्यक्षीभूय प्रतिस्मृतिविद्यां मां बोधयित्वा उक्तवान् यत् एतां विद्याम् अर्जुनम् अपि बोधयतु इति। भवान् तां विद्यां ज्ञात्वा पुनरुच्चारणं कृत्वा अद्य एव उत्तरदिशि प्रस्थानं करोतु इति। अर्जुनः धर्मराजात् प्रतिस्मृतिविद्यां ज्ञात्वा अग्नेः आराधनं कृत्वा प्रदक्षिणां कृतवान्। कवचं, गाण्डीवं, तूणीरं च धृत्वा धौम्यं धर्मराजं च नमस्कृत्य ततः प्रस्थितवान् च। तं प्रेषयितुं किञ्चित् दूरम् आगता द्रौपदी, भवतः कार्ये शुभं भवतु। भवतः अनुपस्थितिः अस्मासु चिन्तां जनयति। भवतः क्षेमम् अभिलाषन्तः वयं भवतः निरीक्षायां भवामः। अस्माकं कष्टं सुखं च भवदधीने अस्ति। निर्विघ्नं भवतः कार्यं साधितं भवतु इति उक्तवती। अर्जुनः अरण्यमार्गेण प्रयाणं कुर्वन् पर्वतान् अतिक्रम्य इन्द्रकीलपर्वतं प्राप्तवान्। वेगेन ततः गमनसमये तिष्ठतु इति वचनं सः श्रुतवान्। एतस्मिन् निर्जनप्रदेशे कः वदति इति चिन्तयन् अर्जुनः परितः अवलोकितवान्। तदा एकस्य वृक्षस्य अधः उपविष्टः कश्चित् तपस्वी तेन दृष्टः। सः कृशकायः चेदपि
ब्रह्मतेजसा प्रकाशमानः आसीत्। अर्जुनः तस्य समीपं गत्वा स्थितवान्। वत्स, भवान् कः? युद्धार्थं प्रस्थितः इव कवचम् आयुधानि च धृत्वा किमर्थं वने सञ्चरन् अस्ति भवान्? अत्र तपस्विनः जितेन्द्रियाः च सन्ति। एतादृशप्रदेशे आयुधस्य आवश्यकता का अस्ति? अतः तानि क्षिपतु इति अर्जुनम् उक्तवान् सः तपस्वी। परन्तु अर्जुनः तत् न अङ्गीकृतवान्। तपस्विनः वचनं व्यर्थं जातम्। तदा तपस्वी, वत्स, भवतः स्वभावेन अहं सन्तुष्टः। अहम् इन्द्रः अस्मि। भवान् यत् इच्छति तत् प्रार्थयतु इति अर्जुनम् उक्तवान्। अर्जुनः इन्द्रं विनयेन नमस्कृत्य, देव, भवतः दिव्यास्त्राणि मह्यं ददातु इति प्रार्थितवान्। तदा इन्द्रः, मूढ, भवते अस्त्राणि किमर्थम्? पुण्यलोकम् एव भवते दास्यामि। तेन भवान् सन्तोषेण जीवितुम् अर्हति इति उक्तवान्। मम सहोदराः अरण्ये कष्टम् अनुभवन्तः जीवनं कुर्वन्ति। एवं सति अहम् एकः एव कथं सुखम् अनुभवेयम्? अहं क्षत्रियः। मम मरणानन्तरम् अपि मम कीर्तिः शाश्वती भवेत्। सुखार्थम् अपकीर्तिं न प्राप्नुयाम् इति अर्जुनः उक्तवान्। इन्द्रः अर्जुनं श्लाघमानः, वत्स, भवता स्वस्य इच्छायाः पूरणार्थम् आदौ शिवस्य दर्शनं करणीयम्। अतः भवान् गत्वा शिवदर्शनं करोतु इति उक्त्वा अदृश्यतां गतः। अनुवर्तते